हरि ओम्। श्रूयते वा आचार्य मम ध्वनिः? नमस्कारः आचार्ये, सुप्रभातं। श्रूयते? आचार्य आचार्य श्रूयते ध्वनिः? भवतां श्रूयते न? आचार्याः सन्ति, तेभ्यः प्रायः न श्रूयमाणं वा ओ, इति। आम्। इदानीं श्रूयते? अधुना श्रूयमाणम्। अस्तु, आरभ्यताम् मातृश्री। आरभामहे। हा। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। श्रीगुरुभ्यो नमः। ह्यः अस्माभिः किं चिन्तनं कृतम् इति चेत् द्वितीयं प्रयोजनं यदुक्तमासीत्, अनुकरणीभूतः यः लतक इति शब्दः वर्तते, तत्र लकारः वर्तते, अतः तत्र कार्यार्थं लकारोपदेशः कर्तव्यः इति यत् प्रयोजनम् उक्तं तद् निराकृतं। तद् निराकर्तुं वार्तिकम् आरब्धमासीत् न्याय्यभावात् कल्पनं संज्ञादिषु इति। अर्थात् यः ऋतकशब्दः सः एव न्याय्यः, सः एव शास्त्रान्वितः इति कृत्वा किं कर्तव्यं, तस्यैव संज्ञादिषु विनियोगः कर्तव्यः, न तु लृतकशब्दस्य। लृतकशब्दः नास्ति, न्याय्यः तावद् लृतकशब्दः एव वर्तते इति कृत्वा सः एव प्रयोक्तव्यः इति कैश्चित् उक्तमासीत्। तत्रैव पुनः अन्यैः किञ्चित् अन्यथापि व्याख्यानं कृतं। न्याय्यः ऋतकशब्दः वर्तते शास्त्रान्वितः इति कृत्वा सः एव संज्ञादिषु कल्प्यते, परन्तु ऋतक इति शब्दोऽपि वर्तते, तस्य परन्तु किं नास्ति, प्रयोगः न क्रियते। तर्हि प्रथमपक्षे ऋतकशब्दः नास्ति इति तैः साधितमासीत्। द्वितीयपक्षे तावत् भेदः अयं वर्तते यत् शब्दः वर्तते परन्तु सः न प्रयुज्यते। सम्यक् वा? अपभ्रंशः, ऋतकशब्दस्य अपभ्रंशत्वेन ऋतकशब्दः वर्तते इति द्वितीयपक्षे प्रतिपादितम् आसीत्। एतावत् स्पष्टं वा? आम्, स्पष्टमस्ति। आम् आचार्य। अग्रे तर्हि अस्तु, लृतकशब्दः नास्ति इति भवद्भिः लृतकशब्दस्य निराकरणं कृतम्, परन्तु तद्भिन्नः कश्चन अन्यः अपि शब्दः वर्तते। लोके लृतकभिन्नः अन्यः शब्दः श्रूयते यत्र लकारः प्राप्यते। तर्हि तत्र कार्यार्थं किं कर्तव्यं, लकारोपदेशः कर्तव्यः भवति इति इतः परम् अग्रे निरूपणं क्रियते। पङ्क्तिं पठन्ति वा? अयं तर्हि यदृच्छाशब्दः अपरिहार्यः लुकिडः लुभिड्डः। कः शब्दः वर्तते? लिपिडः लिपिड्डः इति शब्दः वर्तते। तत्र तर्हि लकारः श्रूयमाणः। तर्हि अत्र यः लकारः वर्तते तत्र अच्कार्यार्थं किं कर्तव्यं, लकारोपदेशः कर्तव्यः भवति खलु इति आक्षेपः। ऋतकलतकयोर्मध्ये शास्त्रान्वितत्वात् ऋतकः एव स्वीकर्तव्यः, न तु लृतकशब्दः इति उक्तं, तस्य निवृत्तिः भवति इति। परन्तु लिपिडः पुनश्च लिपिड्डः इति यदृच्छाशब्दः वर्तते, तर्हि अस्य तु इदानीं किं रिफिडः अथवा तु रिफिड्डः इति शास्त्रान्वितः शब्दः नास्ति इत्यतः केनचिदपि निवृत्तिः भवितुं नार्हति। तस्मात् अत्र अच्कार्यार्थं लकारोपदेशः कर्तव्यः इति आक्षेपः क्रियते। अवगतं वा? यदृच्छाशब्दः लिपिडः पुनश्च लिपिड्डः इति वर्तते, तस्य केनापि निवृत्तिः न भवति इति कृत्वा अत्र अच्कार्यार्थं किं कर्तव्यम्, उपदेशः कर्तव्यः, लकारोपदेशः कर्तव्यः इत्यर्थः। स्पष्टं वा? तदेव उच्यते अयं तर्हि यदृच्छाशब्दः अपरिहार्यः, लिपिडः लिपिड्डः इति यः यदृच्छाशब्दः वर्तते सः तु तत्र तु दोषः नाम तत्र तु कोऽपि परिहारः नास्ति इति कृत्वा तत्र कार्यार्थं किं कर्तव्यं, लकारोपदेशः कर्तव्यः एव इति अर्थः। प्रदीपं पठन्ति वा? अयं तर्हि इति ऋतकशब्दः अन्वाख्यातत्वात् भवतु लृतकशब्दस्य निवर्तकः। ऋफिड ऋफिड्ड इत्येतौ तु अन्वाख्यात्
अन्वाख्यात अन्वाख्यातौ इति अनन्वाख्यातत्वात् तु अनन्वाख्यातत्वात् अनन्वाख्यत्वाद् इति कथं लुफिड लुफिड्ड इत्येतयोः निर्वर्तकौ स्यातामिति भावः। अवगतं वा? पश्यन्तु किं वदन्ति, ऋतकशब्दः कश्चन अन्वाख्यातः वर्तते, अर्थात् शास्त्रान्वितः वर्तते इति कृत्वा तेन लृतकशब्दस्य निवृत्तिः भवति। ऋतकशब्दः अन्वाख्यातत्वात् भवतु लृतकशब्दस्य निवर्तकः, परन्तु रिफिड अनन्तरं रिफिड् इत्येतौ तु शास्त्रान्वितौ न स्तः, तर्हि तस्य अन्वाख्यानं शास्त्रेण न कृतमिति कृत्वा तस्य अनन्वाख्यातत्वात् लिपिड अनन्तरं लिपिड् इत्येतयोः निवर्तकौ भवितुं नार्हतः इत्यर्थः। अवगतम्? आम्। अग्रे पठन्ति वा? एषोऽपि रुफिडः रुफिड्डश्च कथम् अर्तिप्रवृत्तिश्चैव हि लोके लक्ष्यते। फिड फिड्डा फिड्डावौ फिड्डा फिड्डौ उणादिकौ प्रत्ययौ त्रयी च शब्दानां प्रवृत्तिः जातिशब्दाः गुणशब्दाः क्रियाशब्दाः इति न सन्ति यदृच्छाशब्दाः। तर्हि इदानीं किं जातं, तत्र भवद्भिः किम् उक्तं, रिफिड् अनन्तरं रिफिड् इति शब्दः नास्ति शास्त्रान्वितः इति कृत्वा लिफिड लिफिड् इति शब्दयोः निवृत्तिः भवितुं नार्हति इति खलु भवन्तः वदन्तः सन्ति, परन्तु नास्ति, शास्त्रान्वितः रिफिड अनन्तरं रिफिड् इत्येतौ शब्दौ अपि स्तः। कथम् इति अत्र दर्शयति, तत्र अर्थिप्रवृत्तिश्चैव हि लोके लक्ष्यते इति उक्तम्, अर्थात् ऋत इति धातोः प्रवृत्तिः लोके दृश्यते, तर्हि ऋत इति धातोः फिड अनन्तरं फिड्ड इति औणादिकौ प्रत्ययौ यदा योज्येते तदा रिफिड रिफिड्ड इति शब्दः निष्पद्यते। तर्हि रिफिड अनन्तरं रिफिड्ड इत्येतौ अपि शास्त्रान्वितौ एव। उणादयो बहुलम् इत्यनेन सूत्रेण उणादिप्रत्ययः अत्र विधीयते इति कृत्वा किमस्ति, रिफिड अनन्तरं रिफिड् इत्येतयोः शास्त्रान्वितत्वं वर्तते। तर्हि शास्त्रान्वितत्वात् तेन शब्देन लिफिड अनन्तरं लिफिड् इत्येतयोः शब्दयोः निवृत्तिः भविष्यति, तस्मात् तौ शब्दौ न स्तः। तर्हि किं नापेक्षितं, लकारोपदेशः न अपेक्षितः इति जातम्। अवगतम्? अर्थात् आम् भगिनि, आचार्ये अवगतम्। रिफिडस्य स्थाने रिफिड प्रयोगः कर्तव्यः इति। एवं सत्यं, यतः किन्तु लिफिड इति शब्दद्वयमस्ति खलु आचार्य, किं किं किन्तु अत्र वर्ण तु द्वयमस्ति खलु, इत्युक्ते स्वर द्वयमस्ति, तर्हि सावर्ण्यात् वा इति अत्र विचारः। नास्ति खलु, द्वयं सावर्णेन तत्र तस्य द्वयं स्थाने नास्ति खलु, द्वयं नास्ति खलु। लृ तथा च लृ, सत्यं लृ तथा च लृ। इत्युक्ते रिफिड इति यः शब्दः अस्ति खलु, सः वस्तुतः नास्ति, हा, तस्य रिफिड इति शब्देन निवृत्तिः भवति, सः अपभ्रंशः। एवम्, अस्तु अस्तु आचार्य। तर्हि अन्ततो गत्वा इदानीं किं ते वदन्तः सन्ति इत्युक्ते यदृच्छाशब्दाः एव न सन्ति। किं यदृच्छाशब्दाः नैव सन्ति, शब्दानां त्रिधा एव प्रवृत्तिः भवति, जातिशब्दाः गुणशब्दाः क्रियाशब्दाः एव सन्ति, यदृच्छाशब्दाः नैव सन्ति, तर्हि तत्र कार्यं भवतु इत्यतः लकारोपदेशः कर्तव्यः इति नास्ति इति इदानीं निरूपितम्। ज्ञातं वा? आं, स्पष्टमस्ति। पङ्क्तिमहमेकवारं पठामि। एषोऽपि रिफिडः रिफिड्डश्च कथम् अर्तिप्रवृत्तिश्चैव हि लोके लक्ष्यते। फिड फिड्डावौणादिकौ प्रत्ययौ त्रयीजशब्दानां प्रवृत्तिः जातिशब्दाः गुणशब्दाः क्रियाशब्दाः इति न सन्ति यदृच्छाशब्दाः। तर्हि यदृच्छाशब्दाः न सन्ति, अतः यदृच्छाशब्दाः सन्ति तत्र कार्यं भवतु इति धिया लकारोपदेशः न अपेक्षितः इति जातम्। तर्हि द्वितीयं यत् प्रयोजनं, प्रथमं यत् प्रयोजनम् उक्तमासीत् तद् वारितं भवति इदानीं।
यदृच्छाशब्देषु कार्यं भवतु इत्यतः लकारोपदेशः कर्तव्यः इति यदुक्तं तद्वारीतम्। स्पष्टम्? आम् आचार्य। अग्रे पङ्क्तिं पठन्ति वा प्रदीपः? भिडभिड्डयोरुणादि उणादिषु अदर्शनादाः उणादयः इति बाहुलकसिद्धौ एतत् न न न किमस्ति न उद्योतः पठ्यमानः अस्ति। प्रदीपः पठति। क्षम्यताम् आमां क्षम्यताम् हा। एषोऽपि इति उणादयो बहुलम् इत्येतावान् एतौ अन्वाख्यातौ इति भावः अर्तिप्रवृत्तिरिति अर्तेः भिड्डप्रकृतित्वेन प्रवृत्तिरिति अर्थः न सन्ति इति अद्यत्वेऽपि यदा नाम क्रियते तदा प्रशस्यरूपा क्रिया गुणो वा अध्याहारोप्यत इति भावः प्रतिपकारः कृते अध्यारोप्यत अध्यारोप्यते इति भावः। इदानीम् अत्र प्रतिपकारः किं वदनस्ति इत्युक्ते केन सूत्रेण फिड फिड प्रत्ययो विधीयेते इति चेत् उणादयो बहुलम् इति सूत्रमस्ति। तेन सूत्रेण एतयोः प्रत्ययोः विधानं क्रियते। अर्थिप्रवृत्तश्चैव हि लोके लक्ष्यते इति उक्तं। तत्र अर्थिप्रवृत्तिः इत्यस्य अयमाशयः यत् फिड अनन्तरं फिड्ड इत्येतयोः इत्येतौ यौ प्रत्ययौ स्तः तयोः कृते प्रकृतिर्भवति ऋत इति धातुः। ऋत इति प्रकृतेः इति प्रातिपदिकम् इत्यर्थः। तर्हि ऋत इति प्रातिपदिकात् फिड अनन्तरं फिड्ड इत्येतयोः प्रत्ययोः विधानं क्रियते इत्यर्थः। तदेव तत्र उच्यते अर्तेः फिड फिड्ड प्रकृतित्वेन प्रवृत्तिरित्यर्थः। ऋत इति धातुः फिड फिड्ड इति प्रत्ययोः कृते किं भवति प्रकृतिः प्रातिपदिकं भवति इत्यर्थः। सम्यक् वा? अग्रे वदन्ति न सन्ति यदृच्छाशब्दाः इति यद् मूले उक्तं तत् किमर्थम् इति चेत् यदा नामकरणं क्रियते इदानीमपि इदानीन्तनकालेपि तथैव वर्तते। मातापितृभ्यां यदा नाम संस्थाप्यते तदा किञ्चित् तैः मनसि निधाय किमपि नामकरणं क्रियते। मम पुत्रः वा मम पुत्री वा ईदृशी अथवा तु एतादृशः मम पुत्रः भवतु इति मनसि निधाय नामकरणं कुर्वन्ति। प्रशस्यतरं किञ्चित् नाम तैः किं क्रियते संस्थाप्यते। रामः इति नाम संस्थाप्यते। किमर्थं? रामसदृशः अयं मम पुत्रः भवतु इति धिया ते तथा नामकरणं कुर्वन्ति। तर्हि यदृच्छाशब्दाः नैव सन्ति। इदानीन्तनकालेऽपि प्रशस्यरूपा क्रिया अथवा तु गुणं वा मनसि निधाय किं क्रियते? नामकरणं क्रियते इति कृत्वा यदृच्छया कथञ्चित् शब्दः न संस्थाप्यते। सम्यक् वा? तर्हि यदृच्छाशब्दाः न सन्ति इति ज्ञायते। अद्यत्वेऽपि यदा नाम क्रियते तदा प्रशस्यरूपा क्रिया गुणो वा अध्यारोप्यते इति भावः। स्पष्टम्? आम् स्पष्टम् अग्रे प्रयोजनवादिभाष्यम् अन्यथा कृत्वा प्रयोजनमुक्तम् अन्यथा कृत्वा परिहारः सन्ति यदृच्छाशब्दाः इति कृत्वा प्रायः जनमुक्तं न सन्ति इति परिहारः प्रयोजनमुक्तम्। प्रयोजनमुक्तं न सन्ति इति परिहारः समाने चार्थे शास्त्रान्वितः शास्त्रान्वितस्य निवर्तकः भवति तद्यथा देवदत्तशब्दः देवदिन्नशब्दं निवर्तयति न गव्यादीन्। तर्हि इदानीं पूर्वं यत् प्रयोजनमुक्तमासीत् लकारोपदेशः कर्तव्यः इति यत् प्रयोजनमुक्तम् आसीत् तत् कस्मिन् पक्षे उक्तं तैः इति चेत् यदृच्छाशब्दाः सन्ति इति मनसि निधाय तैः किम् उक्तमासीत्? लकारोपदेशस्य प्रयोजनम् उक्तमासीत्। अर्थात् व्युत्पत्तिपक्षे तैः किम् उक्तमासीत्? प्रयोजनं वर्तते इति उक्तम्। परन्तु इदानीं तैः किम् उच्यमानमस्ति इति चेत् यदृच्छाशब्दाः एव न सन्ति इति परिहारः अन्यस्मिन् पक्षे भवद्भिः उत्तरम् अन्यस्मिन् पक्षे दीयमानम्। आक्षेप प्रयोजनमुक्तम् अन्यथा कृत्वा अनन्तरम् इदानीं समाधानमपि अन्यथा कृत्वा भवन्तः वदन्तः सन्ति यदृच्छाशब्दाः सन्ति
इति पक्षे प्रयोजनम् उक्तं। यदृच्छाशब्दाः न सन्ति इति पक्षे भवद्भिः इदानीं किं क्रियमाणमस्ति, परिहारः उच्यमानः अस्ति। तर्हि इदं कथं युज्यते? यस्मिन् पक्षे प्रयोजनम् उक्तं तस्मिन् पक्षे एव परिहारोऽपि वक्तव्यः, परन्तु तत्तु न भवद्भिः इदानीं क्रियमाणं वर्तते। तर्हि इदं न युज्यते इति तेषाम् आक्षेपः। अवगतं वा? आम् अवगतम्। अन्यथा आम्। अव्युत्पत्तिपक्षमादाय किं कृतं, लकार उपदेशस्य प्रयोजनम् उक्तम्। व्युत्पत्तिपक्षमादाय इदानीं भवद्भिः किं क्रियमाणमस्ति, परिहारः क्रियमाणः। इदं न युज्यते इत्यर्थः। तदेव तत्र लिख्यते, अन्यथा कृत्वा प्रयोजनमुक्तम् अन्यथा कृत्वा परिहारः। सन्ति यदृच्छा शब्दाः इति कृत्वा प्रयोजनमुक्तं, न सन्ति इति परिहारः। तर्हि इदं न युज्यते इति प्रयोजनवादिनः आशयः। सम्यक् वा? अग्रे पुनः वदन्ति समाने च अर्थे इत्यनेन भवद्भिः यदुक्तमिदानीं ऋतकशब्दः लितकशब्दस्य निवर्तकः भवति इति, तद् न युज्यते, तद् वक्तुं न शक्यते इति वदन्ति। किमर्थम् इति चेत् समाने च अर्थे शास्त्रान्वितः अशास्त्रान्वितस्य निवर्तकः भवति। एकस्मिन्नेव अर्थे यदि द्वयोः शब्दयोः प्रवृत्तिः, तर्हि तत्र यः अन्वाख्यातः शास्त्रान्वितः यः शब्दः, सः अशास्त्रान्वितं निवर्तयति। एकस्मिन्नेव अर्थे यदि शब्दयोः द्वयोरपि प्रवृत्तिः अस्ति तर्हि केवलं, परन्तु यदि अर्थभेदेन शब्दप्रवृत्तिः, तर्हि तत्र तु किं नास्ति, शास्त्रान्वितेन शब्देन अशास्त्रान्वितस्य निवृत्तिः भवितुं नार्हति। तर्हि प्रकृतेऽपि यदा लृतक इति शब्दः संज्ञात्वेन क्वचित् यदि विनियुज्यते, संज्ञात्वेनैव लृतकशब्दस्य यदि प्रयोगः क्रियते, तर्हि तदा तु सः संज्ञात्वेन प्रयुक्तः भवति इति कृत्वा तस्य पुनः किं न भवितुमर्हति, निवृत्तिः केनापि भवितुं नार्हति। सम्यक् वा? तदेव इदानीम् अत्र अग्रे प्रदीपे पश्यन्तु उच्यमानमस्ति। क्षम्यताम्, प्रदीपस्य पङ्क्तिं पठन्तु, तदा ज्ञायते। अथवा अस्तु, मूले तत्र एकम् उदाहरणं दत्तमस्ति, तत्र समन्वयम् आदौ करोमि। देवदत्त इति यः शब्दः वर्तते, सः देवदत्तशब्दः कदा प्रयुज्यते इति चेत् देवेन दत्तत्वं यस्मिन् वर्तते तस्मिन् देवदत्तशब्दस्य प्रयोगः क्रियते। तस्मिन्नेव अर्थे कदाचित् देवदिन्न इति शब्दस्यापि प्रयोगः कैश्चित् क्रियेत। तर्हि तदा यः देवदत्तशब्दः सः देवदिन्नशब्दं निवर्तयति। किमर्थम् इति चेत् देवदत्त इति यस्मिन् पिण्डे प्रयुक्तं तस्मिन्नेव अर्थे देवदिन्न इति शब्दस्यापि प्रयोगः क्रियमाणः अस्ति इति कृत्वा द्वयोः अपि शब्दयोः किं प्रवृत्तिनिमित्तम् एकमेव। सम्यक् वा? एकस्मिन्नेव अर्थे देवदत्त इति शब्दः अपि प्रयुज्यमानः, देवदिन्नशब्दः अपि प्रयुज्यमानः। तर्हि देवदत्त इति यः शास्त्रान्वितः शब्दः, तेन शास्त्रान्वितेन देवदिन्न इति शब्दस्य निवृत्तिः भवति। परन्तु तदेव देवदत्त इत्यनेन शब्देन गावी इति शब्दस्य निवृत्तिः भवितुं नार्हति। किमर्थम् इति चेत् देवदत्त इति शब्दः यस्मिन् अर्थे प्रयुक्तः तस्मिन् अर्थे गावी शब्दः न प्रयुज्यमानः। सम्यक् वा? अवगतं वा? आचार्य। आम्। स्पष्टमस्ति खलु? अस्तु, तर्हि इदानीं तत्र गावी हा, तत्र गौ शब्दस्य कृते अस्ति न आचार्य, तत्र गावी शब्दस्य इति एवमेवं तत्र सत्यं सत्यं सत्यं। आम्, गोशब्दस्य स्पष्टं अपभ्रंशः गावी इति। आचार्य। तर्हि इदानीं निवृत्तिः भवितुं नार्हति अत्र इति जातं। तर्हि लुतकशब्दः वर्तते। अस्तु, प्रदीपं पठतु। तत्र प्रदीपे उक्तमस्ति, अयं विचारः प्रदीपे अस्ति। अन्यथा कृत्वा इति अव्युत्पत्तिपक्षाश्रयणेन आचार्येण उपदिष्टः लकारः। वार्तिककारस्तु व्युत्पत्तिपक्षाश्रयणेन प्रत्याचष्टे समाने चेति इह च भिन्नार्थत्वम्। लुतकशब्दः हि यदा संज्ञात्वेन विनियुज्यते क्वचित् पिण्डे तदा तच्छब्दस्वरूपाध्यासः लुतके तु विपर्ययः। भिन्नस्वरूपौ चेतौ शब्दाविति भावः।
तर्हि इदानीम् अन्यथा कृत्वा इत्यस्य आशयः अयं वर्तते अव्युत्पत्तिपक्षे लकारोपदेशः कर्तव्यः तस्य प्रयोजनम् उक्तं परन्तु वार्तिककारः इदानीं किं कुर्वन् अस्ति इति चेत् व्युत्पत्तिपक्षमादाय नास्ति लकारोपदेशः न कर्तव्यः इति तस्य प्रत्याख्यानं कुर्वन् वर्तते इत्यर्थः पुनश्च समाने च इति तत्र आरब्धं तत्र किमुच्यमानमस्ति इत्युक्ते ऋतक अनन्तरं लृतक इत्यनयोः शब्दयोः भिन्नार्थत्वं वर्तते समानार्थत्वं नास्ति किमर्थम् इति चेत् लृतक इति शब्दः यदा संज्ञात्वेन क्वचित् प्रयुज्यते तदा तु सः ऋतक इत्यर्थे न प्रयुक्तः अपि तु लृतक इति किं शब्दः स्वरूपं बोधयितुमेव प्रयुज्यते सम्यक् वा यतः कस्यचित् नामकरणम् इदानीं क्रियमाणमस्ति अस्माभिः लृतक इत्येव तर्हि लृतक इति शब्दः ऋतकशब्दे न प्रयुक्तः अपि तु लृतक इत्यर्थे इत्युक्ते क्वचित् पिण्डे एव संज्ञात्वेन तस्य आध्यारोपः क्रियमाणः वर्तते इति कृत्वा ऋतक अनन्तरं लृतक इति शब्दयोः इदानीं भेदः वर्तते एकस्मिन्नेव अर्थे प्रवृत्तिः नास्ति सम्यक् वा तर्हि भिन्नस्वरूपौ एतौ शब्दौ इति कृत्वा ऋतकशब्देन ऋतकशब्दस्य निवृत्तिः भवितुं नार्हति तस्मात् ऋतकशब्दः वर्तते तर्हि तत्र अच्कार्यार्थं किं कर्तव्यं लकारोपदेशः कर्तव्यः भवति इत्याशयः स्पष्टम् आम् स्पष्टम्। हम्म? अस्तु एतावत् भवतु अत्र किमपि प्रष्टव्यमस्ति आचार्य हा हा आम् आचार्य अत्र शङ्का यत् इदानीं यस्य प्रत्याख्यानं न भवति वा प्रकृतिप्रत्ययः न भवति तादृशाः तु शब्दाः भवन्ति एव आचार्ये तर्हि निवृत्ति तु केनपि कस्यपि न भवितुम् अर्हति इति भवितुमर्हति वा भवितुमर्हति खलु यतोहि यतः पश्यन्तु हा इदानीं हा ऋतक अनन्तरं लृतक इत्यत्र लृतक इति शब्दः वस्तुतः नास्ति एव सम्यक् वा परन्तु ऋतक इति शब्दः आम् वर्तते आम् ऋतक आम् इत्यर्थे एव लृतकशब्दस्य प्रयोगः क्रियमाणः वर्तते तर्हि ऋतक इति शब्दः साधु अस्ति इति कृत्वा तस्यैव प्रयोगः कर्तव्यः भवति न तु लृतकशब्दस्य तर्हि आम् ऋतकशब्देन लृतकशब्दः निवर्तते खलु इदानीं आम् आम् सम्यक् वा किन्तु अत्र संज्ञारूपेण लृतक कर्तव्यं तेन अत्र तदा लृतक तदा हा तदा इति निवृत्तिः भवितुं इदानीं नार्हति परिहारः वदति हा तर्हि एतादृश तु सर्वत्र भवति इति वा इति मम शङ्का यतोहि कुत्रापि तस्य नास्ति साधुत्वं तथापि तस्य संज्ञारूपेण कुत्रापि अस्ति चेत् किं कर्तव्यम् इति मम प्रश्नः संज्ञात्वेन प्रयोगः क्रियते चेत् तदा सः केनापि शब्देन तस्य निवृत्तिः वक्तुं न शक्नुमः सः शब्दः अवश्यं भवत्येव आम् किन्तु तस्य आं तर्हि अतः तस्य अर्थबोधः अपि न इत्युक्ते तस्य हा आचार्य कृपया वदन्तु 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 न कृपया वदतु अहं तत्र पृच्छामि पश्यन्तु मया इदानीम् एकस्य बालस्य कृते लृतक इत्येव नाम स्थाप्यते सम्यक् वा ऋतक इति न लृतक इत्येव मया नाम स्थाप्यते चेत् तत्र इदानीं सः मया तस्मिन् पिण्डे लृतकशब्दः प्रयुज्यमानः वर्तते सः यस्मिन् अर्थे प्रयुक्तः तस्मिन् अर्थे अन्यः कोऽपि शब्दः नास्ति यः शास्त्रान्वितः वर्तते तादृशः सम्यक् वा तर्हि शास्त्रान्वितः अन्यः शब्दः नास्ति इति कृत्वा लृतक इति यः इदानीं मया कस्मिंश्चित् पिण्डे प्रयुक्तः शब्दः सः केनापि शब्देन निवृत्तिं न प्राप्नोति तर्हि अवश्यं लृतकशब्दः वर्तते एव तर्हि तत्र कार्यार्थं वा किं कर्तव्यं भवति लकारोपदेशः अवश्यं कर्तव्यः एव भवति आम् आचार्य अवगतं वा आम् अवगतं तर्हि वा एतादृश अन्यत्र भवति वा आम् आम् स्पष्टमस्ति आचार्य स्पष्टता अस्ति किन्तु एतादृशः प्रयोगः कर्तुं शक्यते वा यदा शक्यते तदा तस्य साधुत्वमपि अपेक्षते वा इति प्रश्नः साधुत्वम् अपेक्षते एव इति नास्ति परन्तु वस्तुतः अयं लृतकशब्दः नास्ति इति अग्रे इतोपि उच्यते वस्तुतः नास्ति सः अस्तु यतः सः आम् सः केवलं तत्र किम् अस्माभिः वस्तुतः यदृच्छाशब्दत्वेनैव इदानीं तैः उच्यमानः परन्तु यदृच्छाशब्दाः तु न सन्ति खलु न यतः तत्र लृतक इत्यस्य किमपि किं नास्ति तत्र कोऽपि गुणः वा अथवा साधुत्वं किमपि प्रशस्यक्रिया अपि नास्ति तत्र तर्हि तादृशं नामकरणम् अवश्यं नैव क्रियते सः प्रयोजनवादी स्वपक्षं साधयितुम् एवं निरूपणं कुर्वन् अस्ति तावदेव अस्तु आचार्य स्पष्टम् आम्
एतावत् अवगतम्। भवतु। अद्य अत्र धन्यवादः। समापयामः। आम् अग्रिमं श्वः अनुवर्तयामः। आम् धन्यवादः आचार्य, नमस्कारः। धन्यवादः। प्रायः सर्वेभ्यः अवगतः पाठः इति भावयामः। यदि आम् आचार्य। सन्देहाः सन्ति चेत् पुनः एकवारं वीडियो दृष्ट्वा सन्देहं श्वस्तनीयकक्षायां पुनः परिमार्जनं कर्तुं शक्नुमः। अधुना अत्र समापयामः। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। तत्कर्म यन्न बन्धाय सा विद्याय विमुक्तये आयासाय अपरं कर्म विद्यां न्याशिल्पनैपुणम्।